श्री स्वामी समर्थ. श्री सूक्त पठणाने दररोज आपल्या घरात लक्ष्मीचा वास राहण्यास मदत होते. दररोज लक्ष्मी श्री सूक्त हे दररोज 16 वेळेस ऐकावे किंवा पठण करावे. श्री सूक्त संस्कृत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां. श्री सूक्त पठणाने दररोज आपल्या घरात लक्ष्मीचा वास राहण्यास मदत होते. दररोज लक्ष्मी श्री सूक्त हे दररोज 16 वेळेस ऐकावे किंवा पठण करावे. श्री सूक्त संस्कृत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीमेन शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्वेतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्वेतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्द्यं पुरुषानहम् यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च
श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पञ्चदर्शं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पञ्चदर्शं च
पंचदर्शं च श्रीकामः सततं जपेत। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले आर्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्देयं पुरुषानहं यः शुचिः
प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चंद्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चंद्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेण शतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह
ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकृतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकृतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे निजदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं
जातवेदो म आवह अर्धां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः गोपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह अर्धां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः गोपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्दायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह अर्धां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा
चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्धायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दाशेष्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मादेव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्मुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः शतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्धायः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दाशेष्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत। हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्द्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप
हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मा देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्वेतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्धायः करिणीं यष्टिं सुवर्णां हिममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दाशेष्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजस्रस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यविन्ध्यं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुप हवये श्रीमादेवी ज्योत्सतां कां सुस्मितां हिरण्यप्राकारामार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरण्यं प्रपत्ते अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तपसो द्विजातो वनस्पतिस्तवोक्षेत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्त्रायाश्च बाह्या लक्ष्मीः उपयेतु मा देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धि च सर्वा निर्नुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवयें श्रियें मनसः कामकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीः श्वेतां यशः कर्दमेन प्रजाभूता मयि सम्भवं कर्दमं श्रियं वासये मे कुले मातरं पद्ममालिनीम् आपस्तृजन्तु स्निग्धानि चिक्लीतवसमे गृहे नीचदेवी मातरं श्रियं वासये मे कुले वार्धायः करिणीं यष्टिं सुवर्णां हिममालिनीं सूर्यां हिरण्मयी लक्ष्मीं जातवेदो म आवह आर्दां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयी लक्ष्मीं जातवेदो म आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभुतं गावो दाशेष्वानविन्देयं पुरुषानहं यः शुचिः प्रयुतो भूत्वा चाहुयादाजमन्वहं सूक्तं पंचदर्शं च श्रीकामः सततं जपेत्। फलश्रुती पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे तन्मे भजसी पद्मक्षि येन सौख्यं लभाम्यहम् अश्वदाये गोदाये धनदाये महाधने धनं मे लभता देवी सर्वकामांश्च देहि मे पद्मानने पद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णो मनोनुकुले त्वत्पाद पद्ममयी सन्निधत् स्वं पुत्रं पौत्रं धनं धान्यं हस्तिष्वादिगवे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणं धनम् अस्तु मे वैनतेय सोमं पिबं सोमं पिबतु व्रताः सोमं धनस्य सोमिनो मह्यं ददातु सोमिना न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कुत्पुण्यानां भक्तानां श्रीसूक्तं जपेत सरसी जनलये सरोजहस्ते धवलतारांशुकगन्धमाल्ये शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसिद्ध मह्यमः विष्णुपत्नीं क्षमादेवी माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवी नामाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी
मेहि प्रचोदयात्। श्रीवर्चस्वमायुष्यारोग्ये मा विधात शोभमानं मयेते। धान्यं धनं पशु पुत्रलाभं शतसंवत्सरं दीर्घमायुः इति श्रीसूक्तम्।